वक्षस्थल नित्यवास रसिकां तत्क्षान्ति संवर्धिनी पद्मालंकृत पाणि पल्लव। ओम श्री पद्मावती देव्यै नमः। धनलक्ष्मियै धान्यलक्ष्मियै धरालक्ष्मियै नमो नमः। நமஸ்தே அஷ்ட ஐஸ்வர்ய லக்ஷ்மியை மகாலட்சுமியை நமோ நமக. பக்தர்களே, அஷ்ட ஐஸ்வர்யங்களையும் அள்ளி வழங்கும் ஸ்ரீ மகாலட்சுமி தாயாரின் அம்சமே திருச்செங்கனூர் என வழங்கப்படும் இந்த திருச்சானூரில் தனியாட்சி செய்யும் ஸ்ரீ பத்மாவதி தாயார். அந்த தாயாருக்கு ஸ்ரீ பாஞ்சராத்திர ஆகம பிரகாரம் அவளது மணாளரான சீனிவாச பெருமானோடு நடைபெறும் நித்திய கல்யாண உற்சவம் இது. இதை தரிசித்து தாயாரின் திருவுருளை பெறுவதற்கு பக்தர்களை அழைப்பது டி.கே. லக்ஷ்மி கிருஷ்ண சுவாமி. பக்தர்களே, இன்று குருவாரம், வியாழக்கிழமை, ஆச்சாரியர்களை கௌரவிக்கும் நாள். ஆகவே நாமும் நமது தாயாரை இன்று ஆச்சாரிய ஸ்தானத்தில் வைத்து போற்றுவோம். திருக்கல்யாணத்தின் ஆரம்பத்தில் செய்ய வேண்டிய கலச பூஜை, பின்பு ஸ்ரீ விஸ்வக்சேனரின் ஆராதனம், புண்ணியாக வாசன கைங்கரியம் இவற்றை அர்ச்சக சுவாமி ஒவ்வொன்றாக செய்யவிருக்கிறார். அதைத் தொடர்ந்து தாயாருக்கும் எம்பெருமானுக்கும் சமர்ப்பிக்க இருக்கும் ரட்சைகளுக்கும் முறைப்படி பூஜை நடக்கும். ரட்சை என்றாலே காப்பு. நம் இல்லங்களில் கூட குழந்தைகளை குளிப்பாட்டி விடும்போது தாய்மார்கள் கடைசி சொம்பு ஜலம் விடும்போது ஸ்ரீராம ரக்ஷை என்பார்கள். அதாவது ஸ்ரீராமர் என் குழந்தையை ரட்சிக்கட்டும் என்று. காக்கும் பெருமாளான ஸ்ரீமன் நாராயணன் தானே திரேதாயுகத்தில் தேவர்களையும் ரிஷி முனிவர்களையும் ராட்சசரிடமிருந்து ரட்சிக்க தசரத சக்கரவர்த்தியின் திருமகனாக ஸ்ரீராமபிரானாக அவதாரம் பண்ணினார். ஆகவேதான் குழந்தைகளை தீய சக்திகள் அண்டாமல் இருக்க ஸ்ரீராம ரக்ஷை என்கிறோம். कृतोगम्रणो यद्दे पवित्रमर्चिषि अग्ने विदतमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवसविधः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै भक्वीस्तनुवो वीतपृष्ठाः तया मदन्तस्सधमाद्येषु वयज्ञस्यामपतयोरयीणां वैश्वानरो रश्मिभिर्मा पुनातु आदप्राणेन शिरोमयो भूः या वा पृथिवी पयसावयोभिः तथा वरीयज्ञे मा पुनीतां बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमां येन देवा अपुनता येनापो दिव्यङ्गसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संभृतकं रसं सर्वगं सपोतमश्नाति सुदितं मातरिश्वना पावमानीर्य अध्येति ऋषिभिः संभृतकं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधोदकं पावमानी स्वस्त्ययनीः सुदुघाहि वयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणे समृतकं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणे समृतकं हितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा राजापत्यं पवित्रं सतोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रस्वनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रमणाभिः पुनातु मा जातवेदा मोर्जयन्त्या पुनातु भोद्भुवस्सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः।
प्रायन्तः एव संवत्सर इति संवत्सरे प्रतीति तिष्ठन्ति तस्य त्रीणि च सदानि षष्टिः च स्तोत्रियाः तावतीः संवत्सरस्येति संवत्सरस्य रात्रयः उभे इति एव संवत्सरस्येति संवत्सरस्य रूपे इति आप्नुवन्ति ते सर्गस्थित्या इति सिच्यैः अरिष्ट्यै उत्तरैरिच्युतोत्तरैः अहाभिरिच्यहाभिः चरन्ति षडः इति षड् अहाः भवन्ति षड् वै ऋतवः संवत्सर इति संवत्सरः ऋतुषु एव संवत्सर इति संवत्सरे प्रतीति तिष्ठन्ति गौः च आयुः च मध्यतः सोमो भवतः संवत्सरस्येति संवत्सरस्य एव तद् मिथुनं मध्यतः दधति प्रजननायेति प्रजननाय ज्योतिः अभितः भवति विमोचनमिति विमोचनम् एव तद् छन्दागुंसि एव तद् विमोकमिति विमोकमुयन्ति अथो इति उभयतो ज्योतिषेत्युभयतः ज्योतिषाः एव षडहेनेति षडहेन सुवर्गमिति सुवहागं लोकं यन्ति ब्रह्मवादन इति ब्रह्मवादिनः वदन्ति आसते केन यन्ति इति देवयानेनेति देवयानेन पथा इति ब्रूयात् छन्दागुंसि वै देवयान इति देवयानः पंसाः गायत्री द्रष्टुः जगति ज्योतिः वै गायत्री गौः द्रष्टुः आयुः जगति यत् एते सोमाः भवन्ति देवयानेनेति देवयानेन एव तत् पथायन्ति समानं सामा भवति देवलोक इति देवलोकः वै सामा देवलोकादिति देवलोकात् एव नायन्ति अन्यान्या इत्यन्याः अन्याः ऋचः भवन्ति मनुष्यलोक इति मनुष्यलोकः वै ऋचः मनुष्यलोकादिति मनुष्यलोकात् एव अन्यमन्यमित्यन्यम् अन्यम् देवलोकमिति देवलोकम् अभ्यारोहन्त इत्यभिआरोहन्तः यन्ति अभिवर्त इत्यभिवर्ता ब्रह्मधाममिति ब्रह्मधामं भवति स्वर्गस्येति सुवहागस्य लोकस्य अभिवृत्या इत्यभिवृत्तिः अभिजिदित्यभिजित् भवति स्वर्गस्येति सुवहागस्य लोकस्य अभिजित्या इत्यभिजित्यैः विश्वजिदिति विश्वाजित् भवति विश्वस्य जित्यैः मासि मासीति मासि मासि पृष्ठानि उपेति यन्ति मासि मासीति मासि मासि अधिग्राह्या इत्यधिग्राह्याः गृह्यन्ते मासि मासीति मासि मासि एव वीर्यं दधति मासां प्रतिष्ठित्या इति प्रतिष्ठित्यै उपरिष्टात् मासां पृष्ठानि उपेति यन्ति तस्मात् उपरिष्टात् औषधयः फलं गृह्णन्ति गावः वै एतत् सत्रम् आसदा शृङ्गाः सतीः शृङ्गानि सुशासन्तीः तासां दशमासाः निसन्ना इति निसन्नाः आसन् अथ शृङ्गानि अजायन्त ताः अब्रुवन् अर आत्मा उदिति तिष्ठामा अवेति तं कामम् अरुत्स्महि येन कामेनान्यशदामेति अशदामा इति तासां भूतु वै अब्रुवन् अर्धाः वा यावतीः वा आसामहै एव इमौ द्वादशौ मासौ संवत्सरमिति संवत्सरं सम्पाद्येति सम्पाद्या उदिति तिष्ठामा इति तासां द्वादशे मासि शृङ्गानि प्रेति अवर्तन्त श्रद्धयेति श्रद्धया वा अश्रद्धयेत्यश्रद्धया वा आह इमाः याः तु पराः उभयः वावताः आप्नुवन् याः च शृङ्गानि असन्वन् याः च ऊर्जम् अवारुन्धतेत्यवा अरुन्धता रुध्नोति दशस्विति दशासु मासो उत्तिष्ठन्नित्यतोतिष्ठन् रुध्नोति द्वादशस्विति द्वादशासु यः एवं वेद पदेन खलु वै एते यन्ति विन्दति खलु वै पदेन यन् तत् वै एतत् रुद्धम् अयनं तस्मात् एतत् गोसनीति गोसनि प्रथमे मासि पृष्ठानि उपेति यन्ति मध्यमे उपेति यन्ति उत्तम इत्युत्तमे उपेति यन्ति तत् आहूजां वै त्रिः एकस्य अन्ना उपसीदन्ति इत्युपासीदन्ति चक्रं वै सा अपराभ्यां दोहाभ्यां दुहे अथ कुतः सा धोक्षते यां द्वादश कृत्वा उपसीदन्ति इत्युपासीदन्ति इति संवत्सरमिति संवत्सरम्
सम्पाद्येति सम्पाद्य उत्तमैच्युतमे मासी सकृत् पृष्ठानि उपेति यो तद् यजमानाः यज्ञं पशून् अवेति रुन्धते समुद्रं वै एते अनवारम् अपारं प्रेति प्लवन्ते ये संवत्सरमिति संवत्सरम् उपयन्ति इत्युपायन्ति यत् बृहद्रथन्तरे इति बृहत् रथन्तरे अन्वर्जयुरित्यनो अर्जयो यथा मध्ये समुद्रस्य प्लवम् अन्वर्जयुरित्यनो अर्जयो तादृक् तत् अनुत्सर्गमित्यनुत्सर्गम् बृहद्रथन्तराभ्यामिति बृहत् रथन्तराभ्याम् इत्वा प्रतिष्ठामिति प्रतिष्ठां गच्छन्ति सर्वेभ्यः वै कामेभ्यः सन्धिरिति सन्धिः दुहे एतत् यजमानाः सर्वान् कामान् अवेति रुन्धते समान्यः ऋचः भवन्ति मनुष्यलोक इति मनुष्यलोकः वै ऋचः मनुष्यलोकादिति मनुष्यलोकात् एव नायन्ति अन्यदन्यदित्यन्यत् अन्यत् सामा भवति देवलोक इति देवलोकः वै सामा देवलोकादिति देवलोकात् एव अन्यमन्यमित्यन्यम् अन्यं मनुष्यलोकमिति मनुष्यलोकं प्रत्यवरोहन्त इति प्रति अवरोहन्तः यन्ति जगतीम् अग्रे वेति यन्ति जगतीं वै छन्दाकंसि प्रत्यवरोहन्ति इति प्रति अवरोहन्ति आक्रयणं ग्रहाः बृहत् पृष्ठानि त्रयस्त्रिगंसमिति त्रयः त्रिगंसम् स्तोमाः तस्मात् जायाकंसं गणीयान् प्रत्यवरोहति इति प्रति अवरोहति वैश्वकर्मण इति वैश्वकर्मणः गृह्यते विश्वानि एव तेन कर्माणि यजमानाः वेति रुन्धते आदित्यः गृह्यते यं वै अदितिः अस्याम् एव प्रतीति तिष्ठन्ति अन्योन्यैत्यन्यः अन्यः गृह्यते इति मिथुनत्वायेति मिथुनत्वाय प्रजात्या इति प्राजाति अवान्तरमित्यवान्तरं वै दशरात्रेणेति दशरात्रेण प्रजापतिरिति प्रजापतिः प्रेति अजायतायत् दशरात्र इति दशरात्रः भवति प्रजा इति प्रजाः एव तत् यजमानाः सृजन्ते एतामः वै उदङ्गासौल्बायिनः सत्रस्य ऋद्धिम् उवाच यत् दशरात्र इति दशरात्रः यत् दशरात्र इति दशरात्रः भवति सत्रस्य ऋद्ध्यै असो इति यत् एव पूर्वेषु आहस्वित्यः असो विलोमेति विलोमा क्रियते तस्य एव येषां शान्तिः यदि सोमो ओसकं सुधा अनुवाकं वाकुर्यादित्युपाकुर्यात् पूर्वः वाचं पूर्वः देवताः पूर्वः छन्दागंसि वृङ्क्ते वृषण्वतीमिति वृषण्वतीं प्रतिपदमिति प्रतिपदं कुर्यात् प्रातः सवनादिति प्रातः सवनात् एव येषाम् इन्द्रं वृङ्क्ते अथो इति खलु आहुः सवनमुखे सवनमुख इति सवनमुखे सवनमुखे कार्या इति सवनमुखात् सवनमुखादिति सवनमुखात् सवनमुखात् एव येषाम् इन्द्रं वृङ्क्ते संवेशायेति संवेशाय उपवेशायेत्युपवेशाय गायत्र्याः दृष्टवः जगत्याः अनुष्टव इत्यनुष्टवः पञ्चाः विभूत्या इत्यभिभूति स्वाहा छन्दागंसि वै संवेश इति संवेशः उपवेश इत्युपवेशः छन्दोपरिति छन्दः एव येषाम् छन्दागंसि वृङ्क्ते एष जनीयमिति स जनीयं सस्यं विहव्यमिति विहव्यं सस्यम् अगस्त्यस्य कया सुभीयमिति कया सुभीयं सस्यं एतावत् वै अस्ति यावत् एतत् यावत् एव अस्ति तत् येषां वृङ्क्ते यदि प्रातः सवन इति प्रातः सवने कलशः जीर्येत वैष्णवेषु शिपिविष्टवतीष्विति शिपिविष्टवतीषु सुवीरन् यत् वै यज्ञस्य अतिरिच्यत इत्यतिरिच्यते विष्णुः तत् शिपिविष्टमिति शिपिविष्टम् अभियतीतिरिच्यते तत् विष्णुः शिपिविष्ट इति शिपिविष्टः अतिरिक्त इत्यतिरिक्ते एव अतिरिक्तमित्यतिरिक्तं दधाति अथो इति अतिरिक्तेनेत्यतिरिक्तेन एव अतिरिक्तमित्यतिरिक्तम् आप्त्वा अवेति रुन्धते यदि मध्यन्दिने दीर्येधा वषट्कारनिधनमिति वषट्कार निधनं सामा कुर्युः वषट्कार इति वषट्कारः वै यज्ञस्य
प्रतिष्ठेति प्रतिष्ठा प्रतिष्ठामिति प्रतिष्ठाम् एवायेनत् गमयन्ति यदि तृतीयसवने इति तृतीयसवने एतत् एव षडहैरिति षड् अहैः मासान् सम्पाद्येति सम्पाद्य अहावदिति सृजन्ति षडहैरिति षड् अहैः मासान् सम्पश्यन्तीति सम्पश्यन्ति अर्धमासैरित्यर्धमासैः मासान् सम्पाद्येति सम्पाद्य अहः उदिति सृजन्ति अर्धमासैरित्यर्धमासैः मासान् सम्पश्यन्तीति पश्यन्ति अमावास्येत्यमावास्यया मासान् सम्पाद्येति सम्पाद्य अहः उदिति सृजन्ति अमावास्येत्यमावास्यया अमावास्येत्यमावास्या मासान् सम्पाद्येति सम्पाद्य अहः उदिति सृजन्ति अमावास्येत्यमावास्यया हि मासान् सम्पश्यन्तीति सम्पश्यन्ति पौर्णमास्येति पौर्णमास्या मासान् सम्पाद्येति सम्पाद्य अहः उदिति सृजन्ति पौर्णमास्येति पौर्णमास्या हि मासान् सम्पश्यन्तीति सम्पश्यन्ति यः वै पूर्णे आसिञ्चतीत्या आसिञ्चति परेति सिञ्चति परेति सः सिञ्चति यः पूर्णात् उदचतीत्युत अचति प्राणमिति प्राणम् अस्मिन् सः दधाति यत् पौर्णमास्येति पौर्णमास्या मासान् सम्पाद्येति सम्पाद्य अहः उत्सृजन्ति इत्युत सृजन्ति संवत्सरायेति संवत्सराय एव तत् प्राणमिति प्राणं दधति तत् अन्विति सत्रिणः प्रेति अनन्ति यद् अहः न उत्सृजेयुरित्युत सृजेयुः यथा धृतिः उपनद्ध इत्युपनद्धः विपततीति विपतति एवं संवत्सर इति संवत्सरः वीति पदेत् आर्तिं येति ऋच्छेयुः यत् पौर्णमास्येति पौर्णमास्या मासान् सम्पाद्येति सम्पाद्य अहः उत्सृजन्ति इत्युत सृजन्ति संवत्सरायेति संवत्सराय एव तत् उदानमित्युत अनं दधति तत् अन्विति सत्रिणः उदिति பக்தர்களே, தாயாரின் திருக்கல்யாணத்தில் இப்போது கன்னியாதான நிகழ்வு நடைபெறுள்ளது. ஆஹா, அவளின் திருமேனிதான் என்ன அழகு, என்ன அழகு! ஹிரண்யவர்ண ஹரிணி சுவர்ண ரதஸ்ரதா. பொன்னாலான ஆமூல்ய ஆபரணங்களை அணிந்த ஸ்ரீதேவி தாயார் நம்மை ரட்சிக்கிறாள் என்பது இதன் பொருள். அந்த பொன்னே இங்கு பெண்ணாக வடிவெடுத்தது போல காட்சி அளிக்கிறாள் தாயார். அவள் அணிந்திருக்கும் அந்த வஜ்ர வைடூரிய ஆபரணங்களின் ஒளி தாயாரின் திருமுக மண்டலத்தின் ஒளிக்கு முன்னே தோற்று போகிறது அல்லவா? செந்தாமரை மலரில் செம்பாந்து வீற்றிருக்கும் நந்தா விளக்கே நருந்தார் இளம் கொழுந்தே என்று போற்றினார் அல்லவா கம்ப நாட்டாழ்வார். அதே போல நமது சுவாமி தேசிகனும் மானாதீத பிரதித விபவாம் மங்களம் மங்களானாம் सम्पाद्येति सम्पाद्याः उत्सृजन्ति इत्युत सृजन्ति देवानां येवा तत् यज्ञेन यज्ञं प्रत्यवरोहन्तीति प्रति अवरोहन्ति वीति वै एतत् यज्ञं चिन्तन्ति यत् षडः सन्ततमिति षडः सन्ततं सन्तम् अथ अहः उत्सृजन्ति इत्युत सृजन्ति प्राजापत्यमिति प्राजापत्यं वसुं येति लभन्ते प्रजापतिरिति प्रजापतिः सर्वाः देवताः देवताभिः एव यज्ञं समिति तन्वन्ति यन्ति वै एते सवनात् ये अहः उत्सृजन्ति इत्युत सृजन्ति तुरीयं खलु वै एतत् सवनं यत् सान्नाय्यमिति सान्नाय्यं यत् सान्नाय्यमिति सान्नाय्यं भवति तेन एव सवनात् नायन्ति समुपहूयेति समुपहूय भक्षयन्ति एतत् सोमपीठा इत्येतत् सोमपीठाः हि एतर्हि यथायतनमिति यथा आयतनं वै एतेषां सवनभाज इति सवनभाजः देवताः गच्छन्ति ये अहः
उत्सृजन्ति इत्युत्सृजन्ति अनुसवनमित्यनुसवनं पुरोडासान् निरति भवन्ति यथा यतनादिति यथा आयतनात् एव सवनभाज इति सवनभाजः देवता आह अवेति रुन्धते अष्टाकपालानित्यष्टाकपालान् प्रातः सवन इति प्रातः सवने एकादशकपालानित्येकादशकपालान् माध्यन्दिने सवने द्वादशकपालानिति द्वादशकपालान् तृतीयसवन इति तृतीयसवने छन्दागंसि एव आप्त्वा अवेति रुन्धते वैश्वदेवमिति वैश्वदेवं चरं तृतीयसवन इति तृतीयसवने निरति भवन्ति वैश्वदेवमिति वैश्वदेवं वै तृतीयसवनमिति तृतीयसवनं तेन एव तृतीयसवनादिति तृतीयसवनात् नायन्ति उत्सृज्य इत्युत्सृज्य न उत्सृज्य इत्युत्सृज्य इति मीमागं सन्ते ब्रह्मवादिन इति ब्रह्मवादिनः तत् उ आहुः सृज्यमित्युत्सृज्यम् एव इति अमावास्यायामित्यमावास्यायां च पौर्णमास्यामिति पौर्णमास्यां च उत्सृज्यमित्युत्सृज्यम् इति आहुः एते इति हि यज्ञं महतः इति ते इति तु वा न उत्सृज्ये इत्युत्सृज्ये इति आहुः ये इति अवान्तरमित्यवा अन्तरं यज्ञं भेजते इति या प्रथमा यष्टके दिवि अष्टका तस्याम् उत्सृज्यमित्युत्सृज्यम् इति आहुः एषः वै मासः विसर इति विसरः इति न आदिष्टमित्यादिष्टम् उदिति सृजेयुः यद् आदिष्टमित्यादिष्टम् उत्सृजेयुरित्युत्सृजेयुः यादृशे पुनः पर्याप्लाव इति परि आप्लावे मध्ये षडहस्येति षड् अहस्यां सम्पद्येतेति सम्पद्येत षडहैरिति षड् अहैः हि मासान् सम्पाद्येति सम्पाद्य यत् सप्तमम् अहः तस्मिन् उदिति सृजेयुः तत् अग्नये वसुमत इति वसुमते पुरोडासम् अष्टाकपालमित्यष्टाकपालं निरति वपेयुः ऐन्द्रं दधि इन्द्राय मरुत्वते पुरोडासम् एकादशकपालमित्येकादशकपालं वैश्वदेवमिति वैश्वदेवं द्वादशकपालमिति द्वादशकपालम् अग्नेः वै वसुमत इति वसुमतः प्रातः सवनमिति प्रातः सवनं यद् अग्नये वसुमत इति वसुमते पुरोडासम् अष्टाकपालमित्यष्टाकपालं निर्वपन्ति इति निवपन्ति देवताम् एव तत् भागिनीं कुर्वन्ति सवनम् अष्टाभिः वेदीयन्ति यद् ऐन्द्रं दधि भवति इन्द्रम् एव तत् भागधेयादिति भागधेयात् न च्यावयन्ति इन्द्रस्य वै मरुत्वतः माध्यं दिनं सवनं यदि इन्द्राय मरुत्वते पुरोडासम् एकादशकपालमित्येकादशकपालं निर्वपन्ति इति निवपन्ति देवताम् एव तत् भागिनीं कुर्वन्ति सवनम् एकादशभिरित्येकादशाभिः वेदीयन्ति विश्वेषां वै देवानां प्रभुमतामित्यर्भुमतां तृतीयसवनमिति तृतीयसवनं यद् वैश्वदेवमिति वैश्वदेवं द्वादशकपालमिति द्वादशकपालं निर्वपन्ति इति निवपन्ति देवताः एव तत् भागिनीः कुर्वन्ति सवनं द्वादशभिरिति द्वादशभिः उपेतीयन्ति प्राजापत्यमिति प्राजापत्यं पशुं येति लभन्ते यज्ञः वै प्रजापतिरिति प्रजापतिः यज्ञस्य अननुसर्गायेत्यननुसर्गाय अभिवर्त इत्यभिवर्तः इतः षट् मासः ब्रह्मसाममिति ब्रह्मसामं भवति ब्रह्मा वै अभिवर्त इत्यभिवर्तः ब्रह्मणा एव तत् सुवर्गमिति सुवहागं लोकम् अभिवर्तयन्त इत्यभिवर्तयन्तः यन्ति प्रतिकूलमिति प्रतिकूलम् इव हि इतः सुवर्ग इति सुवहागः लोकः इन्द्रक्रतुं नः येति भरा पिता पुत्रेभ्यः यथा शिक्षा नः अस्मिन् पुरुहूतेति पुरुहूतायामनि जीवाः ज्योतिः असीमहि इति अमुदः आयतामित्यायतां षट् मासः ब्रह्मसाममिति ब्रह्मसामं भवति अयं वै लोकः ज्योतिः प्रजेति प्राजा ज्योतिः
इमम् एव तत् लोकं पश्यन्तः अभिवदन्त इत्यभिवदन्तः ये दीयन्ति देवानां वै अन्तं जग्मुषाम् इन्द्रियं वीर्यम् अपेति अक्रामत् तत् क्रोशेनावेति अरुन्धता तत् क्रोशस्य क्रोशत्वमिति क्रोशत्वं यत् क्रोशेन चात्वालस्यान्ते स्तुवन्ति यज्ञस्य एव अन्तं गत्वा इन्द्रियं वीर्यम् अवेति रुन्धते सत्रस्यध्या आहवनीयस्येत्याहवनीयस्यान्ते स्तुवन्ति अग्निम् एव उपद्रष्टारमित्युपद्रष्टारं कृत्वा ऋद्धिं वेदीयन्ति प्रजापतेर्हृदयेन हविर्धान इति हविधाने अन्तः स्तुवन्ति प्रेमाणम् एव अस्य गच्छन्ति श्लोकेन पुरस्तात् सदसः स्तुवन्ति अनुश्लोकेनेत्यनुश्लोकेन पश्चात् यज्ञस्य एव अन्तं गत्वा श्लोकभाज इति श्लोकभाजः भवन्ति नवभिरिति नवाभिः अध्वर्युः उदिति गायति नवा वै पुरुषे प्राणा इति प्राणाः प्राणानिति प्राणान् एव यजमानेषु दधाति सर्वाः ऐन्द्रियः भवन्ति प्राणेषु इति प्राणेषु एव इन्द्रियं दधति अप्रतिहृताभिरित्यप्रतिहृताभिः उदिति गायति तस्मात् पुरुषः सर्वाणि अन्यानि शीर्ष्णः अङ्गानि प्रतीति अचति शिरः एव न पञ्चदशमिति पञ्चदशम् रथन्तरमिति रथन्तरं भवति इन्द्रियम् एव अवेति रुन्धते सप्तदशमिति सप्तदशम् बृहत् अन्नाद्यस्येत्यन्नाद्यस्यावरुद्ध्या इत्यवरुद्धैः अथो इति प्रेति एव तेन जायन्ते एकविकंसमित्येकविकंसं भद्रं द्विपदास्विति द्विपदासु प्रतिष्ठित्य इति प्रतिष्ठित्यै पत्न्यः उभेति गायन्ति मिथुनत्वायेति मिथुनत्वाय प्रजात्या इति प्राजात्यै प्रजापतिरिति प्रजापतिः पशून् असृजत सः अकामयत आसाम् अहं राज्यं परितीयाम् इति दासाम् राजनेन एव राज्यं परिति ऐते तत् राजनस्य राजनत्वमिति राजनत्वं यत् राजनं भवति प्रजानामिति प्रजानाम् एव तत् यजमानाः राज्यं परिदीयन्ति पञ्चविकंसमिति पञ्चविकंसं भवति प्रजापतेरिति प्रजापतेः आप्ति पञ्चभिरिति पञ्चभिः तिष्ठन्तः स्तुवन्ति देवलोकमिति பக்தர்களே, தாயாரின் திருக்கல்யாணத்தில் இப்போது தாயாருக்கு சமர்ப்பிக்க இருக்கும் திருமாங்கல்யங்களுக்கு அர்க்யம் பாத்தியம் ஆசமனம் போன்ற ஷோடச உபச்சாரங்களை செய்து கொண்டிருக்கிறார் அர்ச்சக சுவாமி. பக்தர்களே, மது என்னும் அசுரனை வெற்றி கொண்ட எம்பெருமானுடைய திருமார்பாகிய பீடத்தை தாயார் தன் ஒளியால் அழகுறச் செய்தாள் அல்லவா? அந்த தாயார் உண்மையில் பார்க்கப் போனால் அவள்தான் அனைவருக்கும் செல்வத்தை தரும் செல்வ மகள். உலகிலேயே பணக்கார கடவுள் யார் என்று கேட்டால் திருப்பதி பெருமாள் என்று தானே சொல்வோம். ஆனால் அந்த சீனிவாசனுக்கே அவரது கல்யாணத்துக்கு கடன் கொடுத்தவர் யார்? குபேரன் தானே. அந்த குபேரனுக்கே ஒரு முறை பணத்தட்டுப்பாடு வந்ததாம். எதிரிகளான அரக்கர்களின் சூழ்ச்சியால் செல்வம் அனைத்தையும் இழந்து தவித்த போது சிவபெருமானிடம் சென்று முறையிட்டாராம். நிறைய நெல்லி மரங்களை நட்டு அதை கவனமாக வளர்த்து வருமாறு, காய் கொடுக்கும் போது என்னை வந்து பார் என்று கூறினாராம் சிவபெருமான். நெல்லிக்கும் இந்த செல்வத்துக்கும் என்ன சம்பந்தம் என்று இருந்தாலும் அவர் சொன்னதற்காக தனது தோட்டத்தில் 1000 நெல்லி மரங்களை நட்டு அதை கவனமாக பராமரித்து வந்தாராம் குபேரன். நாட்கள் கடந்தது. நெல்லி மரங்கள் அனைத்தும் பூத்தது, காய்த்தது. அது மட்டுமல்ல, சொல்லி வைத்தார் போல குபாரனுக்கு செல்வம் கொழித்ததாம். இழந்ததையெல்லாம் திரும்ப கிடைத்ததாம். புதிய செல்வங்களும் பெருகியதாம். இது எப்படி சாத்தியம் என்று புரியாமல் மீண்டும் சிவபெருமானிடம் வந்தானாம். இழந்த செல்வம் கிடைத்ததா என்று சிவபெருமான் கேட்க, பிரபோ, நெல்லி மரங்களுக்கும் செல்வத்துக்கும் உண்டான சம்பந்தம் புரியவில்லையே என்றாராம் குச்சேலன். நீ வைத்தது நெல்லி மரங்கள் அல்ல, அவை லக்ஷ்மி தேவிகள். நீ உரிய முறையில் அவற்றை பராமரித்ததால் நீ செய்த பாவங்கள் தொலந்தி போய் லக்ஷ்மி தேவியின் அருள் பெற்றாய் என்று சிவபெருமான் எப்படி நெல்லி மரத்துக்கும் தேவிக்கும் உள்ள சம்பந்தத்தை சொன்னாராம்.
अष्टि रोचनो रोचमानः शोभनः शोभमान कल्याणः శోభనాలు నీకు నతనికి తగును నెలమూడు శోభనాలు నీకు నతనికి తగును కలకాలము నిత్య కళ్యాణమమ్మ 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 శోభనాలు నీకు నతనికి తగును కలకాలము నిత్య కళ్యాణమమ్మ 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 చామన వర్ణమతడు చామవు నీవు రామనామమతనిది రామవు నీవైతేను చామన వర్ణమతడు చామవు నీవు వామనుడందురతని వామనయనవు నీవు వామనుడందురతని వామనయనవు కళ్యాణమమ్మ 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 నీవు కరిగా చెదాను నీవు కరియానవు హరి పేరాతనికి హరిణే క్షణవు నీవు కరిగా చెదాను నీవు కరియానవు సరి జలధి శాయి జలధి కన్యవు నీవు సరి జలధి శాయి ఒకటే కళ్యాణమమ్మ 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 కళ్యాణమమ్మ
జలజముఖివి నీవు అలమేలు మంగవు నిన్నలమే తాను జలజనాభుడతడు జలజముఖివి నీవు అలమేలు మంగవు నిన్నలమే తాను ఇలలో శ్రీ వెంకటేశుడిటు నిన్ను రానమోచే ఇలలో శ్రీ వెంకటేశుడిటు నిన్ను రానమోచే పిలిచి పేరు చెప్పే పేరు బలమొకటే కళ్యాణమమ్మ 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 నెలమూడు శోభనాలు నీకు నతనికి తగును కలకాలము నిత్స కళ్యాణమమ్మ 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 కళ్యాణమమ్మ.
अर्च्येन वै सहस्रश इति सहस्रासः प्रजापतिरिति प्रजापतिः प्रजा इति प्रजाः असृजताभ्यः इलां देनायिरां लोताम् अवेदि अरुन्धायद् अर्घ्यं भवति प्रजा इति प्रजाः एव तद् यजमानाः सृजन्ते इलान्तं भवति प्रजाभ्यः इति प्रजाभ्यः एव सृष्टाभ्यः इरां लोताम् अवेदि रुन्धते यां समां सत्रं समृद्धमिति समृद्धं क्षोदुकाः तां समां प्रजा इति प्रजाः इषं हि आसाम् ऊर्जम् आददते यां समां यर्धमिति विरुद्धम् अक्षोदुकाः तां समां प्रजा इति प्रजाः न हि आसाम् इषम् ऊर्जम् आददते उत्क्रोधमिच्छतु क्रोधं कुर्वते यथा बन्धात् मुमुचानाः उत्क्रोधमिच्छतु क्रोधं कुर्वते एवम् एव तद् यजमानाः देवबन्धादिति देवबन्धात् मुमुचानाः उत्क्रोधमिच्छतु क्रोधं कुर्वते इषम् ऊर्जम् आत्मन्यदधानाः बाणः सततन्तुरिति सदा तन्तुः भवति सदायुरिति सदा आयुः पुरुषः सतेन्द्रिय इति सदा इन्द्रियः आयुषि एव इन्द्रिये प्रतीति तिष्ठन्ति आजिं धावन्ति अनभिजितस्येत्यनभिजितस्याभिजित्यायत्यभिजित्यै दुन्दुभेन समाघ्नन्ति इति समाघ्नन्ति परमा वै एषा वाक्या दुन्दुभौ परमाम् एव पूर्णाहुतिमुत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा చూడరమ్మ సతులాల శోభాన పాడరమ్మ చూడరమ్మ సతులాల శోభాన పాడరమ్మ కూడున్నది పతి చూడి కుడుతనాంచారి చూడరమ్మ సతులాల శోభాన పాడరమ్మ కూడున్నది పతి చూడి కుడుతనాంచారి శోభాని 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 మహాలక్ష్మియట సింగారాలకే మరుదు కాముని తల్లియట చక్కదనాలకే మరుదు శ్రీ మహాలక్ష్మియట సింగారాలకే మరుదు కాముని తల్లియట చక్కదనాలకే మరుదు సోమునితో బుట్టువట సొంపు కళలకే మరుదు సోమునితో బుట్టువట సొంపు కళలకే మరుదు కోమలాంగి ఈ చూడి కుడుతనాంచారి సోమునితో బుట్టువట సొంపు కళలకే మరుదు కోమలాంగి ఈ చూడి కుడుతనాంచారి
सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ గోవింద